अस्य श्री श्रीराम रक्षास्तोत्र मंत्रस्य बुधकौशिक ऋषिः श्री सीतारामचंद्रो देवता अनुष्टुपचंदः सीताशक्तिः श्रीमान् हनुमान् कीलकं श्रीरामचंद्र प्रीत्यर्थे श्रीराम रक्षास्तोत्र जपे विनियोगः। ध्यानं ध्यायेदाजानुबाहुं द्रुतशरधनुषं बद्धपद्मासनस्थं पीतं वासोवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढ सीतामुखकमल मिललोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरुजटामण्डलं रामचन्द्रम् अधस्तोत्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासितूर्ण धनुर्बाणपाणिं नक्तं चरान्तकं स्वलीलया जगत्त्रातुमाविर्भूतमजं विभुं रामरक्षां पठेत् प्राज्ञः पापाघ्निं सर्वकामदां शिरो मे राघवः पातु फालं दशरथात्मजः कौसल्येयो धृसौ पातु विश्वामित्रप्रियः श्रुति घ्राणं पातु मखत्रातामुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्न्यजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटी पातु शक्तिनी हनुमत्प्रभुः ऊरू रघूत्तमः पातु रक्षः कुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः एतां रामबलोपेतं रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिण छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेतस्य करस्ताः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् नापतः प्रबुद्धो बुद्धकौशिकः
आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ क्षीरकृष्णाजिनाम्बरौ फलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्तैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वदनुष्मतां रक्षः कुलनिहन्तारौ त्रायेतां नो रघुत्तमम् आत्तसद्यधनुषा विशुस्पृशया वक्षया सुगनिशं गसङ्गिनौ रक्षणाय मम रामलक्ष्मणावग्रतः पदि सदैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्मनोरथानच्च रामः पातु स लक्ष्मणः रामौ दाशरथिः सूरो लक्ष्मणानुचरो बलि काकुत्सः पुरुषः पूर्णः कौसल्येयो रघूत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् प्रमेयपराक्रमः इत्येतानि जपे नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः रामं दूर्वादलास्यामं पद्माक्षं पीतवाससं स्तुवल्ति नामभिर्दिवैर्नते संसारिणो नराः रामौ लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्सौ करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामेय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुः नान्यो जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजाम् पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमता वरिष्ठं वातात्मजं वानरयोधमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्
आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानामार्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं। रामो राजमणिः सदा विजयते रामं रामेशं भजे। रामेणाभिहता निशाचरचमो रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं रामेस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरः। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। श्रीरामनाम वरानने इति श्रीबुधकौशिकमुनिः विरचितं श्रीरामरक्षास्तोत्रम्। श्रीरामसहस्रनामस्तोत्रम्। अस्य श्रीरामसहस्रनामस्तोत्रमहामन्त्रस्य भगवानीश्वर ऋषिः अनुष्टुप् छन्दः। श्रीरामः परमात्मा देवता श्रीमान् महाविष्णुरिति बीजं गुणभृन्निर्गुणो महानिति शक्तिः संसारतारको राम इति मन्त्रः सच्चिदानन्दविग्रह इति कीलकम् अक्षयः पुरुषः साक्षीति कवचम् अजेयः सर्वभूतानामित्यस्त्रम् राजीवलोचनः श्रीमानिति ध्यानम् श्रीरामप्रीत्यर्थे दिव्यसहस्रनामजपे विनियोगः। ध्यानम् ध्यायेदाजानुबाहुं धृतसरधनुषं बद्धपद्मासनस्थं पीतं वासो वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरुजटामण्डलं रामचन्द्रम् नीलाम्भोधरकान्तिकान्तमनिशं वीरासनाध्यासिनं मुद्रां ज्ञानमयीं दधानमपरं हस्ताम्बुजं जानुनी सीतां पार्श्वगतां सरोरुहकरां विद्युन्निभां राघवं पश्यन्तीं मुकुटाङ्गदादिविविधा कल्पोज्ज्वलाङ्गं भजे। अथ स्तोत्रम्। राजीवलोचनः श्रीमान् श्रीरामो रघुपुङ्गवः रामभद्रः सदाचारो राजेन्द्रो जानकीपतिः अग्रगण्यो वरेण्यश्च वरदः परमेश्वरः जनार्दनो जितामित्रः पराद्रैकप्रयोजनः विश्वामित्रप्रियोदान्तः शत्रुजिच्चत्रुतापनः सर्वज्ञः सर्वदेवादिः शरण्यो वालिमर्दनः ज्ञानभाव्यो परिच्छेद्यो वाग्मी सत्यव्रतः शुचिः ज्ञानगम्यो दृढप्रज्ञः करध्वंसी प्रतापवान् द्युतिमानात्मवान् वीरो जितक्रोधोरिमर्दनः विश्वरूपो विशालाक्षः प्रभुः परिवृढो दृढः ईशः खड्गधरः श्रीमान् कौसलेयो नसूयकः विपुलांशो महोरस्कः परमेष्ठे परायणः सत्यव्रतः सत्यसन्धो गुरुः परमधार्मिकः लोज्ञो लोकवन्द्यश्च लोकात्मा लोककृत्परः अनादिर्भगवान् सेव्यो जितमायो रघुत्वः रामो दयाकरो दक्षः सर्वज्ञः सर्वपावनः ब्रह्मण्यो नीतिमान् गोप्ता सर्वदेवमयो हरिः सुन्दरः पीतवासाश्च सूत्रकारः पुरातनः सौम्यो महर्षिः कोदण्डी सर्वज्ञः सर्वकोविदः कविः सुग्रीववरदः सर्वपुण्याधिकप्रदः
भव्योजितारि षट्वर्को महोदारो घनासनः सुकीर्तिरादिपुरुषः कान्तः पुण्यकृतागमः अकल्मषश्चतुर्बाहुः सर्वाभासो दुरासदः स्मितभाषी निवृत्तात्मा स्मृतिमान् वीर्यवान् प्रभुः धीरोदान्तो घनश्यामः सर्वायुधविशारदः अध्यात्मयोगनिलयः सुमना लक्ष्मणाग्रजः सर्वतीर्थमयः शूरः सर्वयज्ञफलप्रदः यज्ञस्वरूपी यज्ञेशो जरामरणवर्जितः वर्णाश्रमकरो वर्णी शत्रुजित्पुरुषोत्तमः विभीषणप्रतिष्ठाता परमात्मा परात्परः प्रमाणभूतो दुग्नेयः पूर्णः परपुरञ्जयः अनन्तदृष्टिरानन्दो धनुर्वेदो धनुर्धरः गुणाकरो गुणश्रेष्ठः सच्चिदानन्दविग्रहः अभिवन्द्यो महाकायो विश्वकर्मा विशारदः विनीतात्मा वीतरागस्तपस्वी शोजनेश्वरः कल्याणप्रकृतिकल्पः सर्वेशः सर्वकामदः अक्षयः पुरुषः साक्षी केशवः पुरुषोत्तमः लोकाध्यक्षो महामायो विभीषणवरप्रदः आनन्दविग्रहो ज्योतिर्हनुमत्प्रभुरव्ययः भ्राजिष्णुः सहनो भोक्ता सत्यवादी बहुश्रुतः सुखदः कारणं कर्ता भवबन्धविमोचनः देवचूडामणिर्नेता ब्रह्मण्यो ब्रह्मवर्धनः संसारोत्तारको रामः सर्वदुःखविमोक्षकृत् विद्वत्तमो विश्वकर्ता विश्वहर्ता च विश्वधृत् नित्यो नियतकल्याणः सीताशोकविनाशकृत् काकुत्सः पुण्डरीकाक्षो विश्वामित्रभयापहः मारीचमथनो रामो विराधवदपण्डितः दुःस्वप्ननाशनो रम्यः किरीटी त्रिदशाधिपः महाधनुर्महाकायो भीमो भीमपराक्रमः तत्त्वस्वरूपी तत्त्वज्ञस्तत्त्ववादी सुविक्रमः भूतात्मा भूतकृत्स्वामी कालज्ञानी महापटुः अनिर्विण्णो गुणग्राही निष्कलङ्कः कलङ्कः स्वभावभद्रः शत्रुघ्नः केशवस्थाणुरीश्वरः भूतादिशम्भुरादित्यस्थविष्ठः शाश्वतो ध्रुवः कवची कुण्डली चक्रे खड्गे भक्तजनप्रियः अमृत्युज्जन्मरहितः सर्वजित् सर्वगोचरः अनुत्तमो प्रमेयात्मा सर्वादिर्गुणसागरः समः समात्मा समगो जटामुकुटमण्डितः अजेयः सर्वभूतात्मा विश्वक्सेनो महातपः लोकाध्यक्षो महाबाहुरमृतो वेदवित्तमः सहिष्णुः सत्कतिः शास्ता विश्वयोनिर्महाद्युतिः अतीन्द्रोचितः प्रांशुरूपेन्द्रो वामनो बली धनुर्वेदो विधाता च ब्रह्मा विष्णुश्च शङ्करः हंसो मरीचिर्गोविन्दे रत्नगर्भो महामतिः व्यासो वाचस्पतिः सर्वदर्पितासुरमर्दनः जानकीवल्लभः पूज्यः प्रकटप्रीतिवर्धनः सम्भवोतीन्द्रियो वेद्यो निर्देशो जाम्बवत्प्रभुः मदनो मथनो व्यापी विश्वरूपो निरञ्जनः नारायणोऽग्रणिः साधु जटायुप्रीतिवर्धनः नैकरूपो जगन्नाथः सुरकार्यहितस्वभूः जितक्रोधो जितारातिः प्लवगाधिपराजदः वसुधः सुभुजो नैकमायो भव्यप्रमोदनः चण्डांशुः सिद्धिदः कल्पः शरणागतवत्सलः अगदो रोगहर्ता च मन्त्रज्ञो मन्त्रभावनः सौमित्रिवत्सलो धौर्यो व्यक्ताव्यक्तस्वरूपधृत् वसिष्ठो ग्रामणि श्रीमाननुकूलप्रियं वदः अतुलः सात्विको धीरः सरासनविशारदः ज्येष्ठः सर्वगुणोपेतः शक्तिमांस्ताटकान्तकः वैकुण्ठः प्राणिनां प्राणः कमठः कमलापतिः गोवर्धनधरो मत्स्यरूपः कारुण्यसागरः कुम्भकर्णप्रभेत्ता च गोपी गोपालसंवृतः मायावी व्यापको व्यापी रैणुकेयबलापहः पिनाकमथनो वन्द्यः समर्थो गरुडध्वजः लोकत्रयाश्रयो लोकचरितो भरताग्रजः श्रीधरः सत्कतिर्लोकसाक्षी नारायणो बुधः मनोवेगी मनोरूपी पूर्णः पुरुषपुङ्गवः यदुश्रेष्ठो यदुपतिर्भूता वासासु विक्रमः
तेजोधरोधराधारश्चतुर्मूर्तिर्महानिधिः चाणूरमर्दनो दिव्यः शान्तो भरतवन्दितः सप्तातिगो गभीरात्मा कोमलाङ्गप्रजागरः लोकगर्भस्येषसायी क्षीराब्धिनिलयोमलः आत्मयोनिरदीनात्मा सहस्राक्षः सहस्रपात् अमृतांशुर्महागर्भो निवृत्तविषयस्पृहः त्रिकालज्ञो मुनिः साक्षी विहाय सगतिकृति पच्चन्यः कुमुदो भूता वासकमललोचनः श्रीवत्सवक्षा श्रीवासो वीरः लक्ष्मणाग्रजः लोकाभिरामो लोकारिमर्दनः सेवकप्रियः सनातनतमो मेघश्यामलो राक्षसान्तकृत् दिव्यायुधधरः श्रीमानः प्रमेयो जितेन्द्रियः भूदेववन्द्यो जनकप्रियकृत्प्रपितामहः उत्तमः सात्विकः सत्यः सत्यसन्धस्त्रिविक्रमः सुव्रतः सुलभः सूक्ष्मः सघोषः सुखदः सुधीः दामोदरोच्युतः साङ्गी वामनो मधुराधिपः देवकीनन्दनः सौरी शूरः कैटभमर्दनः सप्ततालप्रभेत्ता च मित्रवंशप्रवर्धनः कालस्वरूपी कालात्मा कालः कल्याणदः कविः संवत्सर ऋतुः पक्षो ह्ययनं दिवसो युगः स्तव्यो विविक्तो निर्लेपः सर्वव्यापी निराकुलः अनादिनिधनः सर्वलोकपूज्यो निरामयः रसो रसज्ञः सारज्ञो लोकसारो रसात्मकः सर्वदुःखातिगो विद्या राशिः परमगोचरः शेषो विशेषो विगतकल्मषो रघुनायकः वर्णश्रेष्ठो वर्णवाह्यो वर्ण्यो वर्ण्यगुणोज्ज्वलः कर्मसाक्ष्यमरश्रेष्ठो देवदेवः सुखप्रदः देवाधिदेवो देवर्षिर्देवासुरनमस्कृतः सर्वदेवमयश्चक्रे साङ्गपाणि रघुत्तमः मनोबुद्धिरहङ्कारः प्रकृतिः पुरुषो व्ययः अहल्यापावनस्वामी पितृभक्तो वरप्रदः न्यायो न्यायी नयि श्रीमान्नयो नगधरो ध्रुवः लक्ष्मी विश्वम्भरा भर्ता देवेन्द्रो बलिमर्दनः वाणारिमर्दनो यज्वानुत्तमो मुनिसेवितः देवाग्रणिः शिवध्यानतत्परः परमः सामगेयप्रियो क्रूरः पुण्यकीर्तिः सुलोचनः पुण्यः पुण्याधिकः पूर्वः पूर्णः पूरयिता रविः जटिलः कल्मषध्वान्तः प्रभञ्जनविभावसुः अव्यक्तलक्षणो व्यक्तो दशास्यद्वीपकेसरी कलानिधिः कलानाथो कमलानन्दवर्धनः जयी जितारिः सर्वादिशमनो भवभञ्जनः अलङ्करिष्णुरचलो रोचिष्णुर्विक्रमोत्तमः आशुः सप्तपतिः सप्तगोचरो रञ्जनो रघुः निःशब्दः प्रणवो माली स्थूलः सूक्ष्मो विलक्षणः आत्मयोनिरयोनिश्च सप्तजिह्वः सहस्रपात् सनातनतमस्रग्वी पेशलोजविनाम्बरः शक्तिमान् शङ्खभृन्नाथः गदा पद्मरथाङ्गभृत् निरीहो निर्विकल्पश्च चिद्रूपो वीतसाध्वसः शताननः सहस्राक्षः शतमूर्तिर्घनप्रभः हृत्पुण्डरीकशयनः कठिनो द्रव एव च उग्रो ग्रहपतिः श्रीमान् समर्थो नर्धनासनः अधर्मशत्रुरक्षोज्ञः पुरुहूतः पुरुश्रुतः ब्रह्मगर्भो बृहद्गर्भो धर्मधेनुर्धनागमः हिरण्यगर्भो ज्योतिष्मान् सुललाटः सुविक्रमः शिवपूजारतः श्रीमान् भवानी प्रियकृत्वसी नरो नारायणश्यामः कपर्दी नीललोहितः रुद्रः पशुपतिस्थाणुर्विश्वामित्रो द्विजेश्वरः मातामहो मातरिस्वा विरिञ्चो विष्टरस्रवाः अक्षोभ्यः सर्वभूतानां चण्डः सत्यपराक्रमः वालखिल्यो महाकल्पः कल्पवृक्षः कलाधरः निराघस्तपनो मोघश्लक्ष्णः परबलापहृत् कदम्भमथनो दिव्यः कम्बुग्रीवः शिवप्रियः शङ्खोनिलः सुनिष्पन्नः सुलभः शिशिरात्मकः असंसृष्टोतिथिः सूरप्रमाथी पापनाशकृत् वसुस्रवः कव्यवाहः प्रतप्तो विश्वभोजनः रामो नीलोत्पलश्यामो ज्ञानस्कन्धो महाद्युतिः पवित्रपादः पापारेर्मणिपूरो नभोगतिः
उत्तारणो दुष्कृतिः दुर्धर्षो दुस्सहो भयः अमृतेशोऽमृतवपुर्धर्मे धर्मकृपाकरः भर्गो विवस्वानादित्यो योगाचार्यो दिवस्पतिः उदारकीर्तिरुद्योगी वाङ्मयः सदसन्मयः नक्षत्रमालीनाकेशस्वाधिष्ठानषडाश्रयः चतुर्वर्गफलो वर्णे शक्तित्रयफलं निधिः निधानगर्भो निर्व्याजो गिरीशो व्यालमर्दनः श्रीवल्लभः शिवारम्भः शान्तिर्भद्रः समञ्जसः भूषयो भूतिकृद्भूतिर्भूषणो भूतवाहनः अकायो भक्तकायस्थः कालज्ञानी महावटुः परार्थवृत्तिरचलो विविक्तश्रुतिसागरः स्वभावभद्रो मध्यस्थः संसारभयनाशनः वेद्यो वैद्यो वियद्गोप्ता सर्वामरमुनीश्वरः सुरेन्द्रकरणं कर्म कर्मकृत्कर्मधोक्षजः ध्येयो धुर्योधराधीशः सङ्कल्पः सर्वरीपतिः परमार्थगुरुर्वृद्धः शुचिराश्रितवत्सलः विष्णुर्जिष्णुर्विभुर्वन्द्यो यज्ञेशो यज्ञपालकः प्रभविष्णुग्रसिष्णुश्च लोकात्मा लोकभावनः केशवः केशिहा काव्यः कविः कारणकारणं कालकर्ता कालशेषो वासुदेवः पुरुष्टुतः आदिकर्ता वराहश्च माधवो मधुसूदनः नारायणो नरो हंसो विश्वक्सेनो जनार्दनः विश्वकर्ता महायज्ञो ज्योतिष्मान् पुरुषोत्तमः वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः नारसिंहो महाभीमो वक्रदंष्ट्रो नखायुधः आदिदेवो जगत्कर्ता योगीशो गरुडध्वजः गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः पद्मनाभो हृषीकेशो धाता दामोदरप्रभुः त्रिविक्रमस्त्रिलोकेशो ब्रह्मेशः प्रीतिवर्धनः वामनो दुष्टदमनो गोविन्दो गोपवल्लभः भक्तप्रियोच्युतः सत्यः सत्यकीर्तिधृतिस्मृतिः कारुण्यं करुणो व्यासः पापः शान्तिवर्धनः संन्यासी शास्त्रतत्त्वज्ञो मन्दरात्रिनिकेतनः बदरीनिलयः शान्तस्तपस्वी वैद्युतप्रभः भूतावासो गुहावासः श्रीनिवासः श्रियपतिः तपोवासो मुदावासः सत्यवासः सनातनः पुरुषः पुष्करः पुण्यः पुष्कराक्षो महेश्वरः पूर्णमूर्तिः पुराणज्ञः पुण्यदः पुण्यवर्धनः शङ्खे चक्रगदी साङ्गी लाङ्गली मुसलीहली किरीटी कुण्डली हारी मेखली कवची ध्वजी योद्धा जेता महावीर्यः शत्रुजित् शत्रुतापनः शास्ता शास्त्रकरः शास्त्रं शङ्करः शङ्करस्तुतः सारथिः सात्विकः स्वामी सामवेदप्रियः समः पवनः संहतः शक्तिः सम्पूर्णाङ्गः समृद्धिमान् स्वर्गदः कामदः श्रीदः कीर्तिदो कीर्तिनाशनः मोक्षदः पुण्डरीकाक्षः क्षीराब्धिः कृतकेतनः सर्वात्मा सर्वलोकेशः प्रेरकः पापनाशनः सर्वव्यापी जगन्नाथः सर्वलोकमहेश्वरः सर्गस्थित्यन्तकृद्देवः सर्वलोकसुखावहः अक्षय्यः शाश्वतोऽनन्तक्षयवृद्धिविवर्जितः निर्लेपो निर्गुणः सूक्ष्मो निर्विकारो निरञ्जनः सर्वोपाधिविनिर्मुक्तः सत्तामात्रव्यवस्थितः अधिकारे विभुर्नित्यः परमात्मा सनातनः अचलो निर्मलो व्यापी नित्यतृप्तो निराश्रयः श्यामो युवा लोहिताक्षो दीप्तास्योमितभाषणः आजानुबाहुः सुमुखः सिंहस्कन्धो महाभुजः सत्यवान् गुणसम्पन्नः स्वयं तेजः सुदीप्तिमान् कालात्मा भगवान् कालः कालचक्रप्रवर्तकः नारायणः परञ्ज्योतिः परमात्मा सनातनः विश्वसृट्विश्वगोप्ता च विश्वभोक्ता च शाश्वतः विश्वेश्वरो विश्वमूर्तिर्विश्वात्मा विश्वभावनः सर्वभूतसहृच्छान्तः सर्वभूतानुकम्पनः सर्वेश्वरेश्वरः सर्वश्रीमानाश्रितवत्सलः सर्वगः सर्वभूतेशः सर्वभूताशयस्थितः अभ्यन्तरस्थस्तमसश्चेत्ता नारायणः परः अनादिनिधनस्रष्टा प्रजापतिपतिर्हरिः
नरसिंहो हृषीकेशः सर्वात्मा सर्वदृग्वसी जगदस्तस्थुषश्चैव प्रभुर्नेता सनातनः कर्ता धाता विधाता च सर्वेषां प्रभुरीश्वरः सहस्रमूर्तिर्विश्वात्मा विष्णुर्विश्वदृगव्ययः पुराणपुरुषः स्रष्टा सहस्राक्षः सहस्रपात् तत्त्वं नारायणो विष्णुर्वासुदेवः सनातनः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परं ज्योतिः परं धाम पराकाशः परात्परः अच्युतः पुरुषः कृष्णः शाश्वतः शिव ईश्वरः नित्यः सर्वगतस्थाणुरुग्रः साक्षी प्रजापतिः हिरण्यगर्भः सविता लोककृल्लोकभृद्विभुः रामः श्रीमान् महाविष्णुर्जिष्णुर्देवहितावहः तत्त्वात्मा तारकं ब्रह्मा शाश्वतः सर्वसिद्धिदः अकारवाच्यो भगवान् श्रीर्भो लीलापतिः पुमान् सर्वलोकेश्वरः श्रीमान् सर्वज्ञः सर्वतोमुखः स्वामी सुशीलः सुलभः सर्वज्ञः सर्वशक्तिमान् नित्यः सम्पूर्णकामश्च नैसर्गिकसुहृत्सुखी कृपापीयूषजलधिः शरण्यः सर्वदेहिनां श्रीमन्नारायणः स्वामी जगतां पतिरीश्वरः श्रीशः शरण्यो भूतानां संश्रिताभीष्टदायकः अनन्तः श्रीपति रामो गुणभुण्णिर्गुणो महान् इति श्री आनन्दरामायणे वाल्मीकिये श्रीरामसहस्रनामस्तोत्रम् नाम रामायणम् राम राम जय राजा राम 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 जय सीता राम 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 जय राजा राम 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 जय सीता राम शुद्ध ब्रह्म परात्पर राम कालात्मक परमेश्वर राम शेषतल्प सुख नेत्रित राम ब्रह्माद्यमरा प्रार्थित राम
రాజేంద్ర రఘుపుంగవ ఓ రఘుధీరా రాక్షసాంతక రణధీరా రఘుకుల తిలక రఘువీరా హస్తమునందు కోదండము ఎదురులేని నీ దివ్య బాణము అసురమర్దనం అనవరతం ఆపన్నులకు అనుమోదం జయ జయ రామ శ్రీరామ జానకి రామ శ్రీరామ పావన చరిత గుణధామ పురాణ పురుష వరధామ అన్నార్తులకు అభ్యాగతము భయ విహ్వలులకు అభయహస్తము శత్రుమూకలకు కాలదండము ఆర్తుల ఆపదలవ సాధనము సర్వ సంపదల దాతృత్వము కోర్కెలు తీర్చే కల్పవృక్షము సర్వలోకముల ప్రీతి పాత్రము తారక మంత్రము నీదు నామము జయ జయ రామ శ్రీరామ జానకి రామ శ్రీరామ పావన చరిత గుణధామ పురాణ పురుష వరధామ అతి పవిత్రము నీ పదరజము స్పర్శకు అహల్య శాప విముక్తం మత్త గజము పంచాస్య రూపము విరళ వక్షము శ్యామవర్ణము జనరక్షకము దీక్షాదక్షం ఆపదుద్ధార ఆపన్న హస్తం ముని పుంగవుల సంకీర్తనము అతి మధురము నీ పుణ్య చరితము జయ జయ రామ శ్రీరామ జానకి రామ శ్రీరామ పావన చరిత గుణధామ పురాణ పురుష వరధామ కళ్యాణ రూప కారణ జన్మ రవికుల తిలక రవిచంద్ర యాగజనిత ఓ వరపుత్ర దశరథ నందన శ్రీరామచంద్ర వేదాంత వేద్య సత్య స్వరూప తాప కారణ ప్రతాప రూప సర్వదేవతా శక్తి స్వరూప శశాంక వదన శాంత స్వరూప జయ జయ రామ శ్రీరామ జానకి రామ శ్రీరామ పావన చరిత గుణధామ పురాణ పురుష వరధామ కౌసల్య దశరథ పుత్ర రత్నము విశ్వామిత్రుని ప్రియధనము మునివర గణముల పూజితము మిథిలాపుర జన మోహకము అసుర తాటకి హంతకము మారీచ సుబాహుఘాతకము శివధనస్సునే ఎక్కుపెట్ట జనకాత్మజముదమున పాణి గ్రహణము జయ జయ రామ శ్రీరామ జానకి రామ శ్రీరామ పావన చరిత గుణధామ పురాణ పురుష వరధామ అగణిత గుణగణ భూషితము అరవిందాక్షిత శోభితము పున్నమి చంద్రుని ప్రదీపము అవని తనయ అమితానందము మిథిలా నగర
నగరీ సంతసము సీతారాముల కళ్యాణము కన్నుల నిండుగా వైభోగము కమనీయం కడు రమణీయము జయ జయ రామ శ్రీరామ జానకి రామ శ్రీరామ పావన చరిత గుణధామ పురాణ పురుష వరధామ మందర కొండెము ప్రభావము కైకేయి లోభ చింతనము దశరథ వరముల బంధనము రామచంద్రునికి వనవాసము పితృవాక్య పరిపాలనము సీతాలక్ష్మణ సమేతము కానల జనుటకు సంకల్పము అయోధ్య ప్రజల సంతాపము జయ జయ రామ శ్రీరామ జానకి రామ శ్రీరామ పావన చరిత గుణధామ పురాణ పురుష వరధామ వనవాసము కై సాగే పయనము సీతాలక్ష్మణానువర్తనము దండకారణ్య అరణ్యమందున మునివరాగస్త్య దర్శనము దివ్యధనువు అక్షయతూణీరం దివ్య ఖడ్గము ప్రసాదము ముహుని నామపై గోదారి తరణం పంచవటి నందు ఆశ్రమ వరణం జయ జయ రామ శ్రీరామ జానకి రామ శ్రీరామ పావన చరిత గుణధామ పురాణ పురుష వరధామ పాదుకలు భ్రాత భరతునకిచ్చి దండకారణ్య ప్రవేశము అసురి శూర్పణక గర్వాపహరణం అసురమూకలా ఖండ ఖండనం రావణాసురుని క్రోధావేశం రాముని చంపగ తీవ్ర శపథము సీతాపహరణకు పథక రచనము బంగరు జింకగా మారీచు వేషము జయ జయ రామ శ్రీరామ జానకి రామ శ్రీరామ పావన చరిత గుణధామ పురాణ పురుష వరధామ కాంచన హరిణము కాంచిన జానకి ఇష్ట ప్రాప్తికై అభ్యర్థనము ఛేదనమునకై వెడలె రాముడు ఆర్తనాదముతో చనెను లక్ష్మణుడు మునివేషములో రావణాసురుడు అపహరించెను జానకి మాతను వెనుదిరిగి కనిన రామ లక్ష్మణులు అసుర మాయలకు హతాశులైరి జయ జయ రామ శ్రీరామ జానకి రామ శ్రీరామ పావన చరిత గుణధామ పురాణ పురుష వరధామ
పండితుడు సుగ్రీవు పట్టాభిషేకం సుగ్రీవాజ్ఞన సీతాన్వేషణకు కిష్కింధనందు మేళనము రామకార్యము నెరవేర్చుటకై నలుచెరగుల జని వానర సైన్యం శతయోజనములు లంఘించి హనుమ చేరెను లంకారాజ్యం. జయ జయ రామ శ్రీరామ జానకి రామ శ్రీరామ పావన చరిత గుణధామ పురాణ పురుష వరధామ. కపివరేణ్యుడు అణువణువును అన్వేషణ చేసే కడకు చేరెను అశోకవనమును అవనీసుతను కన్నులగాంచెను శోక సంద్రమున మునిగిన సీతను భిన్న మనముతో సమీపించెను రాముని అంగులి భువి సుతకిచ్చి లంక దహించి రాముని చేరెను. నదితో వానర సైన్యం సేతు బంధనం విభీషణుని ముఖవచనముతో రావణు పైన యుద్ధ ప్రకటనం రణమున మూర్ఛిల్లిన లక్ష్మణుకు హనుమ స్వాంతనము సంజీవనితో రావణాసురుని అంతము చేయగ విభీషణుడు లంకారాజయ్యెను. గజానకి మాత సురవర ముని గణ ప్రస్తుతి పొందెను అమిత మోదమున స్వాగతించగా రామచంద్రుడు అయోధ్య చేరెను. సకల జనులు సుఖ శాంతుల నొందగ రామరాజ్యమే వెళ్ళి వెలిసెను. యజ్ఞయాగములు తపోఫలముల ముని పొంగవులు ప్రసన్న తొందెను. శ్రీరామ జానకి రామ శ్రీరామ పావన చరిత గుణధామ పురాణ పురుష వరధామ. సకల సుగుణముల సుసంపన్నుడు వీర విక్రమాధీరుడు శూరుడు మూర్తిమంతమగు సుందర రూపుడు సత్యధర్మముల నిత్యవర్తనుడు వైరి గుండెలు భయ విహ్వలమున కంపితమునర్చు ధీరోదాత్తుడు ధర్మాధర్మము విచక్షణముతో పాలన చేసే ధర్మనిరతుడు. ఉపకారమును మనమున నిలిపిన కృతజ్ఞుడు అనవరతమున్ను సత్యవాక్కులను పలికిన మానుష రూపుడు. సర్వావస్థల
సచలిత దక్షుడు దృఢ మనస్కుడు రాఘవుడు సత్ప్రవర్తనుడు భూత దయాళుడు సకల విద్యల పారంగతుడు జయ జయ రామ శ్రీరామ జానకి రామ శ్రీరామ పావన చరిత గుణధామ పురాణ పురుష వరధామ సర్వకార్యములు చతురతతో నెరవేర్చే బహు సమర్థుడు అవరోధములను అధిగమించగల స్థైర్యము నిండిన ధైర్యవంతుడు ఒడిదుడుకులలో నిగ్రహించుకొను నిశ్చలాంగుడు మనోనిప్పరుడు క్రోధావేశము సదా జయించే అచల చిత్తుడు కాంతిమంతుడు జయ జయ రామ శ్రీరామ జానకి రామ శ్రీరామ పావన చరిత గుణధామ పురాణ పురుష వరధామ బాహ్యాంతరముల గ్రంథము నిండిన ప్రియదర్శనుడు సుందర రూపుడు అవసరమున అచలించు మనస్కుడు పరుల ఉన్నతికి అసూయ చెందడు మానవాళికి నడవడి నేర్పిన ఆదర్శ